बहुराजस्फोजानि राजास्तूलकभारालिङ्गितानि नमो नमः। आचार्यः संयोजयति। यज्ञेन यज्ञमयदन्तदेवा दानि धर्माणि व्रतमन्यासन् देकनाममभिमानसन्ते यत्ते पूर्वे साध्या सन्ति देवाः। ॐ ऐं क्लौं ऐं लघुवाराहीयम्बिकानि नमो नमः। यो वेदा ब्रह्मणो वेद अमृतेनामृतं प्रीं तस्मै ब्रह्मदा ब्रह्मादा आदूयते रदान्तदो आचार्या गुण्डमध्ये बलिमादाय पूर्वे ब्रह्मणे स्वाहा, पश्चिमे विष्णवे स्वाहा, दक्षिणे रुद्राय स्वाहा, उत्तरे ईश्वराय स्वाहा।